ओके। अच्युताय नमः। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम भूः ओम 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 ममोपात्त समस्त दुरितक्षय द्वारा श्री परमेश्वर प्रीत्यर्थं करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वर महागणपति पूजां करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वर महागणपति पूजां करिष्ये। अप उपस्पृश्य ओम गणानां त्वा गणपतिगं मवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिः तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओं भूर्भुवस्सुरोमस्मिन् बिम्बे वल्लभाम्बा समेत श्री महागणपति मूषक वाहन सहितं महागणपतिं ध्यायामि आवाहयामि। महागणपतये नमः। नवरत्न सिंहासनं समर्पयामि। पादयोः पाद्यं समर्पयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। मधुपर्कस्नानं समर्पयामि। भूर्भुवस्सुवः शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। वस्त्रयज्ञोपवीत उत्तरीयाभरणार्थम् अक्षतान् समर्पयामि। दिव्यपरिमलगन्धान् धारयामि। गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि। अक्षतान् समर्पयामि। पुष्पैः पूजयामि। ओम सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णकाय नमः। लंबोदराय नमः। विकटाय नमः। विघ्नराजाय नमः। विनायकाय नमः। धूमकेतवे नमः। गणाध्यक्षाय नमः। भालचन्द्राय नमः। गजाननाय नमः। वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। हेरम्भाय नमः। स्कन्दपूर्वजाय नमः। सिद्धिविनायक स्वामिने नमः। महागणपतये नमः। नानाविधानि परिमल पत्रपुष्पाणि समर्पयामि। धूपार्तं दीपार्तं अक्षतान् समर्पयामि। भूर्भुवस्सुवः। स्वाहा ब्रह्मणे स्वाहा। महागणपतये नमः। काश्मीरफलं महानैवेद्यं निवेदयामि। अमृताभिधानमसि आचमनीयं समर्पयामि। भूर्भुवस्सुवः। कर्पूरताम्बूलार्थम् अक्षतान् समर्पयामि। समस्तोपचारान् समर्पयामि। नमो नमो गणेशाय। नमस्ते शिवसूनवे निर्विघ्नं कुरु मे देवा। नमामि त्वां गणाधिपाय शिवो नाम रूपाभ्यां। या देवी सर्वमंगलहातयो संस्मरणात् पुंसां सर्वतो जयमंगलं। कल्याणाद्भुतगात्राय काञ्चिदार्थप्रदायिने श्रीमते वेङ्कटनाथाय श्रीनिवासाय ते नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ओम महागणपतये नमः। समस्तोपचारान् समर्पयामि। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम भूः
ओम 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 ममोपात्य समस्त दुरित क्षय द्वारा श्री परमेश्वर प्रीत्यर्थम तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेः अंग्रियुगं स्मरामि अपवित्र पवित्रो वा सर्वावस्थांगतो विवाय स्मरेत् पुंडरीकाक्षं सबाह्याभ्यन्तरशुचि मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीरामस्मरणेनैव व्यपवति न संशयः श्रीराम राम रामातिर्विष्णुः सदा वारो नक्षत्रं विष्णुरेव च योगश्च करणं चैव सर्वं विष्णुमयं जगते श्रीगोविन्द गोविन्द गोविन्दाद्य श्रीभगवतः महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणा द्वितीयवरार्धे श्वेतवराकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये शार्वरिनाम संवत्सरे दक्षिणायने शरदृतौ तुलामासे शुक्लपक्षेद्य पौर्णम्यां शुभतिथौ वासरः स्थिरवासरयुक्तायाम् अश्विनी नक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां वर्तमानायां पौर्णमास्यायां शुभतिथौ ममोपात्त समस्त दुरित क्षय द्वारा श्री परमेश्वर प्रीत्यर्थम अस्माकं सर्वेषां सह कुटुंबानां एतत् समूहस्थानां सर्वेषाम् आगतानाम् अनागतानां सर्वेषां भक्तमहाजनानां सह कुटुंबानां सर्वेषां भारतीयानां सह कुटुंबानां विश्वमानवानां सर्वेषां सह कुटुंबानां प्राणिनां वृक्षाणां च आरोग्यदृढगात्रता सिद्ध्यर्थं सर्वविघ्नबाधा निवर्त्यर्थं अष्टैश्वर्य प्राप्त्यर्थं सिद्धि बुद्धि प्रदायक महागणपति कटाक्षेण बालकानां बालिकानां बुद्धि मेधा प्रतिभा सिद्ध्यर्थम अस्माकं सर्वेषाम् आरोग्यदृढगात्रता सिद्ध्यर्थम वयम् अन्योन्य साहाय्येन यावच्छक्ति महागणपति षोडशोपचार पूजां कृत्वा गणपति अथर्वशीर्ष पठनं च अष्टोत्तर सहितं नारायणीय पठनं करिष्यामः आदौ कलशादि पूजां च करिष्ये पूर्वोक्त प्रकारेण वयम् अन्योन्य साहाय्येन यावच्छक्ति महागणपति ध्यान आवाहनादि षोडशोपचार पूजां कृत्वा गणपति अथर्वशीर्ष पठनं च गणपति अष्टोत्तर शतनामावली सहितं नारायणीयं च पठनं करिष्यामः आदौ कलशादि पूजां च करिष्ये उपस्पृश्य ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादनम् महागणपतये नमः समस्तोपचारान् समर्पयामि ओं कलशाय नमः दिव्यगन्धान् धारयामि ओं गायै नमो यमुनायै नमो गोदावर्यै नमो नर्मदे नमो सिन्धुवे नमो कावेर्यै नमो सप्तकोटि महातीर्थान्यावाहयामि कलशमुखे विष्णुकण्ठे रुद्रत्वमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्तुतः कुक्षोतु सागराः सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदोदय यजुर्वेदः सामवेदो अथर्वणाङ्गैश्वर्यः आयान्तु महागणपति पूजार्थं दुरितक्षयकारका कलशजलेन सर्व उपकरणानि प्रोक्ष्य आत्मानं च प्रोक्ष्य आत्मने नमः दिव्यगन्धान् धारयामि. Everyone ensure that you have something at your forehead. Ladies, tie your hair. Gents, ladies, both should have something at the forehead. Don't keep the forehead empty. आत्मने नमो मंतरात्मने नमो जीवात्मने नमो परमात्मने नमो ज्ञानात्मने नमो योगात्मने नमो देहो जीवालय प्रोक्तो जीवो देवः सनातनः त्यजेद अज्ञान निर्माल्यं सोहं भावेन पूजयेत्.
ओम गुंगुरुभ्यो नमः। ओम गंगणपतये नमः। ओम आधारशक्तये नमः। ओम मूलप्रकृतये नमः। ओम आदिकूर्माय नमः। ओम आदिवराहाय नमः। ओम पृथिव्यै नमः। ओम रत्नमण्डपाय नमः। ओम रत्नवैदिकाय नमः। ओम श्वेतच्छत्राय नमः। ओम कल्पकवृक्षाय नमः। ओम सीतचामराभ्यां नमः। ओम अनंताय सकलशक्तियुक्त योगपीठासनाय नमः। ओम इष्टदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। ओम अवशिष्टदेवताभ्यो नमः। ओम समस्तोपचारान् समर्पयामि। अथ गणपति पूजा। ओम गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिर्सीदसादनं तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम भूर्भुवस्सुरः अस्मिन् बिम्बे येषु बिम्बेषु महागणपतिं ध्यायामि। महागणपतिं ध्यायामि। महागणपतये नमः। ओम गं गणपतये नमः। नवरत्न सिंहासनं समर्पयामि। ओम गं गणपतये नमः। नवरत्न सिंहासनं समर्पयामि। ओम गं गणपतये नमः। पादयोः पाद्यं समर्पयामि। ओम गं गणपतये नमः। हस्तयोः अर्घ्यं समर्पयामि। ओम गं गणपतये नमः। मुखेः आचमनीयं समर्पयामि। ओम गं गणपतये नमः। मधुपर्कस्नानं समर्पयामि। ओम गं गणपतये नमः। शुद्धोदक स्नानं समर्पयामि। स्नानानन्तरं आचमनीयं समर्पयामि। ओम गं गणपतये नमः। वस्त्रार्थं पुष्पाणि समर्पयामि। ओम गं गणपतये नमः। यज्ञोपवीत उत्तरीय आभरणार्थं पुष्पाणि समर्पयामि। ओम गं गणपतये नमः। दिव्यश्री गन्धान् धारयामि। गन्धस्योपरि हरिद्राचूर्णं समर्पयामि। ओम अक्षतान् समर्पयामि। ओम गं गणपतये नमः। दूर्वांकुरां समर्पयामि। ओम गं गणपतये नमः। पुष्पमालां समर्पयामि। पुष्पैः पूजयामि। ओम सुमुखाय नमः। ओम एकदन्ताय नमः। ओम कपिलाय नमः। ओम गजकर्णकाय नमः। ओम लंबोदराय नमः। ओम विकटाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। ओम धूमकेतवे नमः। ओम गणाध्यक्षाय नमः। ओम फालचंद्राय नमः। ओम गजाननाय नमः। ओम वक्रतुंडाय नमः। ओम शूर्पकर्णाय नमः। ओम हेरंभाय नमः। ओम स्कंदपूर्वजाय नमः। ओम वरसिद्धिविनायकाय नमः। ओम महागणपतये नमः। ओम भवस्य देवस्य सुताय नमः। ओम शर्वस्य देवस्य सुताय नमः। ओम ईशानस्य देवस्य सुताय नमः। ओम पशुपतेर्देवस्य सुताय नमः। ओम उग्रस्य देवस्य सुताय नमः। ओम भीमस्य देवस्य सुताय नमः। ओम महतो देवस्य सुताय नमः। ओम महागणपतये नमः। नानाविध परिमल पत्र पुष्पाणि समर्पयामि। अथ अष्टोत्तरशतनामावली।
अथ अष्टोत्तरशतनामावली। ओम ओम गजाननाय नमः। ओम गणाध्यक्षाय नमः। ओम विघ्नराजाय नमः। ओम विनायकाय नमः। ओम द्वैमातुराय नमः। ओम सुमुखाय नमः। ओम प्रमुखाय नमः। ओम सन्मुखाय नमः। ओम कृतिने नमः। ओम ज्ञानदीपाय नमः। ओम सुखनिधये नमः। ओम सुराध्यक्षाय नमः। ओम सुरारिभेदे ओम सुरारिभीदे ओम सुरारभिदे नमः। ओम महागणपतये नमः। ओम मान्याय नमः। ओम महामान्याय नमः। ओम मृडात्मजाय नमः। ओम पुराणपुरुषाय नमः। ओम पूष्णे नमः। ओम पुष्करिणे नमः। ओम पुण्यकृते नमः। ओम अग्रगण्याय नमः। ओम अग्रपूज्याय नमः। ओम अग्रगामिने नमः। ओम चामीकरप्रभाय नमः। ओम सर्वस्मै नमः। ओम सर्वोपास्याय नमः। ओम सर्वकर्त्रे नमः। ओम सर्वनेत्रे नमः। ओम सर्वसिद्धिप्रदाय नमः। ओम सर्वसिद्धाय नमः। ओम सर्ववन्द्याय नमः। ओम महाकालाय नमः। ओम महाबलाय नमः। ओम हेरंभाय नमः। ओम लंबजठराय नमः। ओम ह्रस्वग्रीवाय नमः। ओम महोदराय नमः। ओम मदोत्कटाय नमः। ओम महावीराय नमः। ओम मंत्रिणे नमः। ओम मंगलदाय नमः। ओम प्रथमाचार्याय नमः। ओम प्राज्ञाय नमः। ओम प्रमोदाय नमः। ओम मोदकप्रियाय नमः। ओम धृतिमते नमः। ओम मतिमते नमः। ओम कामिने नमः। ओम कपित्थप्रियाय नमः। ओम ब्रह्मचारिणे नमः। ओम ब्रह्मरूपिणे नमः। ओम ब्रह्मविदे नमः। ओम ब्रह्मवंदिताय नमः। ओम जिष्णवे नमः। ओम विष्णुप्रियाय नमः। ओम भक्तजीविताय नमः। ओम जितमन्मथाय नमः। ओम ऐश्वर्यदाय नमः। ओम गुहज्यायसे नमः। ओम सिद्धिसेविताय नमः। ओम विघ्नकर्त्रे नमः। ओम विघ्नहर्त्रे नमः। ओम विश्वनेत्रे नमः। ओम विरजे नमः। ओम स्वराजे नमः। ओम विराजे नमः। ओम स्वराजे नमः। ओम श्रीपते नमः। ओम वाक्पतये नमः। ओम श्रीमते नमः। ओम श्रृंगारिणे नमः। ओम श्रितवत्सलाय नमः। ओम शिवप्रियाय नमः। ओम शीघ्रकारिणे नमः। ओम शाश्वताय नमः। ओम शिवनंदनाय नमः। ओम बलोद्धाय नमः। ओम भक्तनिधये नमः। ओम भावगम्याय नमः। ओम भावात्मजाय नमः। ओम महते नमः। ओम मंगलदायिने नमः। ओम महेशाय नमः। ओम महिताय नमः। ओम सत्यधर्मिणे नमः। ओम सदाधारणे नमः। ओम सदाधराय नमः। ओम सत्याय नमः। ओम सत्यपराक्रमाय नमः। ओम शुभांगाय नमः। ओम शुभ्रदंताय नमः। ओम शुभदाय नमः। ओम शुभविग्रहाय नमः। ओम पंचपातकनाशने नमः। ओम पार्वती प्रियनंदनाय नमः। ओम विश्वेशाय नमः। ओम विबुध आराध्यपदाय नमः। ओम वीरवराग्रगाय नमः। ओम कुमारगुरवन्द्याय नमः। ओम कुंजरासुरभंजनाय नमः। ओम वल्लभाय नमः। ओम वराभयकराम्बुजाय नमः। ओम सुधाकलश हस्ताय नमः। ओम सुधाकरकलाधराय नमः। ओम पंचहस्ताय नमः। ओम प्रधानेशाय नमः। ओम पुरातनाय नमः।
ओम वरसिद्धि विनायक स्वामिने नमः। ओम अष्टोत्तर शतनामावलिं समर्पयामि। अथ गणपति अथर्वशीर्ष पठनम्। ओम भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांति। अथ गणेश सर्वशीर्षं व्याख्यास्यामः। ओम लं नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं हर्तासि, त्वमेव केवलं धर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरो। गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानम्, सगंहिता सन्धिः। सैषा गणेश विद्या गणकर्षिः, निसृद्गायत्री छन्दः, गणपतिर्देवता। ओं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतं
आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। ओम महागणपतये नमः। ओम गंगणपतये नमः। धूपमाघ्रापयामि। ओम गंगणपतये नमः। प्रत्यक्षदीपं संदर्शयामि। धूपदीपानन्तरम् आचमनीयं समर्पयामि। भूर्भुवः सुवः। ओम भूर्भुवः सुवः। प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। महागणपतये नमः। ओम गंगणपतये नमः। काश्मीरफलं महानैवेद्यं निवेदयामि। अमृताभिधानमसि आचमनीयं समर्पयामि। भूर्भुवः सुवः। कर्पूरताम्बूलार्थं पुष्पाणि समर्पयामि। ओम महागणपतये नमः। समस्तोपचारान् समर्पयामि। दीपाराधना। दीपराजाय नमः। गन्धपुष्पधूपदीपैः सकलाराधने स्वर्चितम्। ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। महागणपतये नमः। विघ्नकर्ताय नमः। विघ्नहर्ताय नमः। ओम महागणपतये नमः। सन्मंगल प्राप्त्यर्थं कर्पूर नीराजनं संदर्शयामि। आचमनीयं समर्पयामि। रक्षां धारयामि। ओम मरा इन्द्रस्तोमेन पंचदशेन मध्यमितं वातेन सहकरेण रक्षां धारयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। महागणपतये नमः। वेदोक्तमन्त्रपुष्पं समर्पयामि। सुवर्णपुष्पं समर्पयामि। छत्र चामरादि समस्त राजोपचारान् वेदोपचारान् समर्पयामि। प्रदक्षिण नमस्कार। ओम यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। प्रकृष्टपापनाशाय अभीष्टफलसिद्धये प्रदक्षिणं करोमि त्वा प्रसीद परमेश्वर। गजाननं भूतगणादिसेवितं कवित्तजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजम्। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। महागणपतये नमः। प्रदक्षिण प्रार्थना नमस्कारान् समर्पयामि। ओम अग्निमीळे पुरोहितं यज्ञस्य देव मृत्युजं होतारं रत्नधातमम् इषेत्वोर्जेत्वापायवस्थोपायवस्तदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। अग्नायाहि वीतये गृणानो हव्यतातये निहोता सत्सि बर्हिषि शन्नो देवीरविष्टय आपो भवन्तु वीतये। शय्योरविस्रवन्तु नः अगाधो दर्शपूर्णमासो व्याख्यास्यामः। प्रातरग्निहोत्रं हुत्वा
अन्यमाहवनीयं प्रणीय अग्निनन्वा ददाति नकतश्रियोऽन्यमग्निं प्रणयति परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेण मार्गेण महिं महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। अथ फलश्रुति। प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरतीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वा अग्नि भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यः समिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणात् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यान् प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति य एवं वेद इत्युपनिषत् सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। अथ नारायणीय पठनम्। Yeah, you can start.
गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। आदौ देवकी देवी गर्भजननं गोपीगृहे पालनं मायापूतन जीवदापहरणं गोवर्धनोद्धारणं कंसच्छेदन कौरवादिहननं कुन्तीसुतापालनं एतद्भागवतं पुराणगदितं श्रीकृष्णलीलामृतम्। श्रीहरये नमः। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। नारायणाखिल गुरो भगवन्नमस्ते श्रीहरये नमः। दशकं 73 भगवतः मधुरापुरयात्रा। निशमय्य तवाधयानवार्तां वृषमार्ता पशुपालबालिकास्ताः किमिदं कथन्वितीमाः समवेताः परिदेवितान्यकुर्वन् करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः बदनः किमु दैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमित्याश्वसितावधूरकार्षीः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदुतद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लवानां मनसा चानुगतोऽथ वल्लवानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्या पुलकावृतो ययौ त्वां किमु शीतलिमा महाञ्जले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम्। नारायणाखिल गुरो भगवन्नमस्ते श्रीहरये नमः। दशकं 74 भगवतः मधुरापुरी प्रवेशः। सम्प्राप्तो मधुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीमीक्षितुम् प्राप्तो राजपथं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यतगण्यपुण्यनिगलैः आकृष्यमाणो किं त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत्
हारिण्यस्त्वदुरस्थलीवदयिते मन्दस्मितः प्रौढिवन् नैर्मल्योल्लसिता कचौकरुचिवन् भ्राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकम् कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृताः सोऽप्यापपुण्यां गतिं भूयो वायकमेकमायतमतिं तोषेण वेषोचितं दाश्वांसं स्वपदं निनेत सुकृतं को वेद जीवात्मनां मालाभिस्तबकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददाः तस्या महान्तं हृदि चित्तस्थां ऋजुतामध प्रथयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नादेष्टम्बतः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन् आलेपदात्र्या तया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममहाहर्षोल्लसन् देवकी वक्षोज प्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरी महोत्सववतीं कोदण्डशालां रजन् माधुर्येण तु तेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णात् समरोपयः किल समाक्राङ्क्षीरभाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भदूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयते कंसस्यापि च वेपतुस्तदुदितः कोदण्डखण्डद्वयी चण्डाभ्याहदरक्षिपूरुषरवैः उत्कोलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनाद् वादेश संरक्ष माम् नारायणाखिल गुरो भगवन् नमस्ते श्रीहरये नमः। दशकं 75 कंसवधः। प्रातः सन्द्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लदूर्ये सङ्घे राज्ञां च मञ्जानभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौदाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गदो भूः कुपितकुवलया पीडनागावलीढम् पापिष्ठापेहि मार्गाद् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोताद् अधिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोऽथ गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापत्य भूमौ पुनरभिपततः तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलकमहितमः मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशेति
गृह्णानं दन्तमंसे युधमथ हलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः हंहो धन्यो हि नन्दो न हि पशुपालाङ्गनानो यशोदां नो धन्ये क्षणा स्मः त्रिजगति वयमेवेति सर्वे शशंसुः पूर्णब्रह्मैव साक्षात् निरवधि परमानन्द सान्द्र प्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनैः तावदावेदितो भूः दृष्ट्वा स त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामञ्जाबिभेदे जडझटिति मिथो मुष्टिपातातिरूक्षम् उत्पादापादनाकर्षण विविधरणान्यासतां तत्र चित्रं मृत्योः प्रागेव मल्ल प्रभुरगमदयं भूरिशो गन्धमोक्षान् हाधिकष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो वृजामः त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मणविगलदसुं बोधयामासिदोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिनां नष्टशिष्टैर्दधावे कंसः संवार्य दूर्यं खलमदिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषद्दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्झन्हुदञ्झत् खड्गव्यावल्गतुः सङ्ग्रहमपि च हठात् प्रागृहीरौघ्रसेनिं सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतितां नाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गदात्मा सभेजे सायुज्यं तद्वधोता परमपरमियं वासना कालनेमेः तद्भ्रातृर्नष्टपिष्ट्वां द्रुतमथ पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्जोद्धवममरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् नारायणाखिलगुरो भगवन्नमस्ते श्रीहरये नमः। दशकं 76 उद्धवदूत्यम् गत्वा सान्दीपनिमत चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनात् आहृतं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगान् आदयन् पाञ्चजन्यं स्मृत्वा पशुपसुदृशः प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तं किञ्जामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपि शुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमयामास नन्दं ह्यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्याः समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदाम् अप्यलं विस्मरन्त्यः
श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथ पायाः आश्लेषाणाम् अमृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्थकावाम् रासक्रीडालुलितललितं विश्लथत्येशपाशं मन्दोद्भिन्नश्रमजलगणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवचनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः भूयस्ताभिर्मुदितमदिभिः त्वन्मयीभिर्वधूभिः तद्वद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथस्यैव चोत्स्वापलापाः चेष्टा प्रायस्त्वदनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधायां मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीं येष्यामिद्रागनुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढतां सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यादिति तव गिरा सोऽकरोन्निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयौघात् नारायणाखिल गुरो भगवन्नमस्ति श्रीहरये नमः। दशकं 77 उपश्लोक उत्पत्तिः जरासन्धादि युद्धम् सैरन्ध्र्यास्तदनुचिरं स्मरातुरायां यातो भूसुललितमुद्धवेन सार्धम् आवासं त्वदुपगमोत्सवं सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमाददतीं मुदा रहसितां रमयाञ्च कृषे सुखम् पृष्ठावरं पुनरसा ववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुध एव कामं सामीप्यमस्त्वनिशमित्यपि नाब्रवीकिम् ततो भवान् देव निशासुकासुचित् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदास्तान्त्वतन्त्रविद्बभौ अक्रूरमन्दिरमितोऽथ बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन एनं विसृज्य विपिनागत पाण्डवेयवृत्तं विवेदित तथा धृतराष्ट्रचेष्टाम् विघाताज्जामातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्दत्यनवधिरुषां देध मथुराम् रथाद्यैर्द्योलब्धैः कतिपयबलस्त्वं बलयुधस्त्रयो विंशत्यक्षौहिणि तदुपनीतं समकृताः बद्धं बलादतबलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेषदिग्जय समाहृत विश्वसैन्यान् पुण्यस्ततो हि बलपौरुषवान् तदानीम् भग्नः सलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया विदित षोडश कृत्वा एवम् अक्षौहिणी शिव शिवास्य जगन्त विष्णो सम्भूय सैकनवति त्रिशतं तदानीम्
अष्टादशेस्य समरे समुपेयुषे त्वं दृष्ट्वा पुरोधयवनं यवनत्रिकोट्या त्वष्ट्रा विधाप्य पुरमाशुपयोधि मध्ये तत्राथयोगबलतः स्वजनाननैषीः पद्भ्यां त्वं पद्ममालीं चकित इव पुरा निर्गतो धावमानो म्लेच्छेशेनानुयातो वद सुकृतविहीनेन शैलेन्यलैषीः सुप्तेनान्ध्र्याहतेन द्रुतमथमुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्ते सुललितवपुषा तस्तिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरविततिषुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्याञ्च भक्तिं धुतसकलमला मोक्षमप्याशुदत्वां कार्यं हिंसा विशुद्ध्यै तपयिति च तदा प्रार्थलोकप्रतीत्यै तदनु मथुरां गत्वा हत्वा च मूं यवनाहृतां मगधपतिना मार्गे सैन्यः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय बलायितो जलधिनगरीं यातो वादालयेश्वर पाहि माम् नारायणाखिल गुरो भगवन् नमस्ते श्रीहरये नमः नारायण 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 यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्तजन्ते यत्र पूर्वे साध्याः सन्ति देवाः तावहावहजातो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योश्वान् विन्देयं पुरुषानहम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् ॐ भूर्भुवस्सुरो महागणपतये नमः आवाहनं न जानामि विसर्जनं पूजाविधिं न जानामि क्षम्यतां करुणाकराः ॐ अनेन महागणपति पूजा विधानेन च नारायणीय पठनेन च अस्माकं सर्वेषां सहकुटुम्बानाम् एतत् समूहस्थानां सर्वेषां भक्तमहाजनानां समस्त भारतवासीनां समस्त विश्वमानवानां सर्वेषां सहकुटुम्बानां सर्वे प्राणिनां च वृक्षाणां लतानां च अरण्यकानां च अरोगदृढगात्रता सिद्धिप्रदश्च भूयातिथि भवन्तो महान्तो नु गृह्णन्तु तथास्तु ॐ समस्त सन्मङ्गलानि भवन्तु उत्तरोत्तराभिवृद्धिरस्तु तथास्तु। So we have completed the Mahaganapati Puja and also Narayaniya Pathanam. Actually, I do not remember if there was anything pending. In case someone of you all remember on the talk, let me know. Otherwise, we can conclude it here itself. If there is anything, or if you have any questions, otherwise, I'm sure that many of you all are also attending the other classes, so everything is covered there again. So if there are any questions, or if you remember, if I was saying something and I have stopped it in between, because I think couple of weeks we did not have this talk. My suggestion is that you must continue, Rajesh. I know, but on my point is I'm just asking if someone remembers where did we stop last time. I think I was talking about karma, prarabdha karma, if you remember. Was anything
told on prarabdha karma, sanchita karma and agami karma. Karma and karma phala. That's over. Correct, that is over, right? Yes. Yeah. So, I mean, I had planned only up to that. But in case if there are any questions or anything, let me know. I do agree that I have no problem to say few things more and keep adding on. Surely it's a knowledge sharing. But if there are questions or if there are any specific queries, first ask that, and after that, if not, let me think of something what I can take a small topic. Any queries? Okay. If there are no queries, then I will let us understand something. About the karma, you can, one more, You want to know more about karma? Yeah, More about karma. Okay. Okay, let me take again karma. relevant also. Yeah. See, we said that karma is not the action, but it is the action and the response, or what is the feedback what you get, the result of the karma phala what you get. This is what is called karma, and it is not something which is visible, it is adrishtam. It cannot be visible, but then because the karma itself is adrishtam, what is there in our mind, it is not the action, but it is what is in our mind. The intent is what is prompting the karma phala. So if that is unseen, then even the response will be unseen. And the response what comes to us is in the form of sukha and dukkha. So if I do punya karma, I will have to experience sukha. If I do papa karma, I will have to experience dukkha. And if I do punya papa mix and it comes back to me, then it is khatta mita, both will be together. For example, I said that if a mother gives birth to a child, will you call it sukha or dukkha? The pain she undergoes is dukkha, but the pleasure of getting the child is a sukha. So both happens at the same time to the same person, and these are nice examples of khatta mita. So you'll have both together exhausted at the same time. Now, whatever in this janma, we have got a certain experiences of sukha dukkha which has already come and which are going to come till we die. That set of whatever timely it gets opened out. See, as we said that every fruit does not get fructified at the same time in one tree. So there will be some fruits which will become ripen fast, some will become ripen later on, and every day the gardener will start removing which are the ones which can be removed out and ripened externally and then given. So same way, Ishvara has already decided a certain prarabdha, and that prarabdha is coming from the accumulated sanchita, which is a mix of sukha and dukkha, which unfolds in our life at period of time. Okay, so as the DNA has already got encrypted certain things inside us as we are born, like that, that's how we understand the science. So when we say that why is this person behaving like this, we say it is in his DNA. Means what? It is already encrypted. He will behave like that only, that is his nature. Why is he got this problem? His DNA has it. Then why did you not know it before? You will know it only when it unfolds. That something similar to DNA is what this karma phala is. It will get unfolded at that time when it is supposed to get ripened out. And that is the time you will understand it and you will experience it as sukha or dukkha. And that gets exhausted. Now during the time of experiencing, see, understand this is a cycle now. I did something, I got a result. That result, when I am experiencing it, I am again having a thought. That is creating the next one. Correct? So this chain is always going on and it never stops. It never stops. Not only after death, you again will get another janma and you will continue to do this. Like that, millions and millions of janma will continue, and then you will be experiencing sukha dukkha,
and never going out of this, what we call in our term as, it is not a merry-go-round, it is called a sorry-go-round. You are actually stuck, and this cycle of birth and death is called samsara. Now the question will come, did karma come first or janma come first? So I had mentioned that this is something like what we call chicken and egg, or the seed and the tree. Which came first? Then you will ask, the first seed, I will say it came from the first tree. First tree, it came from the first seed. So there is no answer to it. And hence we say, so far as you are going to look at this system in a linear fashion, you will have a problem. But the moment you join the start and end together and it has become a cyclic fashion, then you don't know where is the start and where is the end. And that is why we called karma and janma as anadi, which doesn't have an adi. Anadi, that means it will be going on for millions of years. It will continue millions of years unless you put an end to it. That means, do we have a choice to put an end? 100% you have a choice. 100%. Every person, every human being has this choice of having a goal to be out of this samsara, which is continuous death and birth. And how do you get it? And that coming out of this sorry-go-round is called moksha. When you say this person has got moksha, means he is now no more, or she is now no more in the cycle of birth and death. Okay. Then how does that happen? That happens only with knowledge. We have to understand this. If birth and death is happening, it is happening because of our ignorance. If there is darkness, what is the solution for it? Light. Correct? If there is, so any problem will have, suppose there is darkness, how much ever if I do puja, will it work? No, you need a light. Correct? If I am hungry, how much ever I do anything other than eating, it is not going to work. Same way, the ignorance becomes the cause of samsara. And what ignorance? What ignorance of what? We have many ignorances. And the answer is ignorance of ourself. That is the beauty of it. Ignorance of ourself, true self, is the reason for samsara, and knowledge of true self obviously will be the solution to come out of samsara. So when you become fully knowledgeable about yourself, the true knowledge of yourself or self, there is no your and mine here now. When we say self, it is that consciousness or atma or soul or Brahman. When we get that true knowledge, that is the time you will be, and if you are always with that knowledge, then you will go out of the samsara. You have no more janmas. Then what happened to all which I had bundled and come till this janma? Yes, it will straight away go in a fraction of a second. How does this chamatkar happen? Yes, that chamatkar 100% will happen, because very clearly that is what Ishvara clearly gives a promise. Yathai dhamsi samiddhogni bhasmasat kurute arjuna jnanagni dagdha karmanam bhasmasat kurute tatha. Bhagavad Gita, very, very clearly, crystal clear. Yathai dhamsi samiddhogni. As you take a fire and put the stick, samidha stick into it, and as the fire can extinguish it completely, burn it off into ashes, same way with the jnanam fire, when you are working, all your karma phalas will completely get washed away in a fraction of a second. But for that you need to, and that jnanam is not going to come by itself. Please understand, if we remember, we said how many purusharthas are there? If anyone remembers how many purushartha
Purushartha means my will, my goal, my objective. How many are there? We had categorized it into 4. Artha, Kama, Dharma and Moksha. Correct? Artha, material. Kama, desire. Dharma, the righteousness. And Moksha is freedom from this cycle of birth and death. Now, if moksha can be a goal, clearly a smart goal, where you fix the time that in this period of time I will learn and I will become myself completely out of this bondage. And once you achieve that moksha with that knowledge, once you achieve that knowledge, moksha is there. And the beauty is when you understand that knowledge, you understand that you are ever mukta. You were always free, but I, because of my ignorance, always thought that I am bound. So removal of this ignorance is the true knowledge. No new knowledge is going to come. For example, if I say close your eyes and ask, is my eyes experiencing me? Is my nose experiencing me? Do you need any of your this mouth, ears, eyes to tell that me, or is it beyond that experience? Still you know it is me. Okay, you will say I know it from my mind. I'll say throw the mind also away. Still, in the sleep, your mind is not there, your buddhi is not there. Don't you still know that you are there? That experiencer, the subject, is ever there. Okay, and how this is easily understood is, if you go to see a movie, every movie is always casted on the screen. Tell me one movie which is not on a screen. Can you see a movie without a screen? Never possible. You will say, okay, I remove the screen and still the movie can be seen. I will say the screen is the wall then. There has to be something on which the movie will run. It cannot be on air. If that is possible, then you should telecast it on the sky and show it to me. Will it be possible to see the movie? No. So you need a screen on which the movie runs. Which is real? The screen is real or the movie is real? The screen is real. But at any point of the time, do you see the screen or do you see the movie? I never see the screen. I always want to see the movie. Why? Movie is ever changing. Movie has got a lot of variation. It has got a lot of excitement. But the screen is simply sitting there blank. Nothing else is there. But tell me, without the screen, can you see the movie? No. Anytime during seeing the movie, do you see the screen? I see the screen, but I am never aware that there is a screen. Correct? Now there is a screen, there is a movie which is ever changing, there is a screen which is never changing. The screen is independent of the movie is totally dependent on the screen, and when I go to see the movie, I never recognize that there is a screen, but I always enjoy the movie and come out. Next time I pay the money, sit in the same seat on the same screen, see another movie. Correct? What does that mean? The movie is ever changing, and that is not me. The screen is me. So whenever we see ourselves as our body, our mind, our intellect, and that is the ignorance which says that I am that. But the moment you see you're that Atma Swarupa, which is the screen, and rest everything keeps coming and going as a shadow, like a dream. Tell me, who creates a dream? Who creates a dream? Does someone else from outside come and create the dream, or you create the dream? You yourself create the dream. Who lives the dream? You yourself will live the dream. And who kills the dream? You yourself kill the dream. That means you are the generator, you are the operator, you are the destroyer. That means you are the god of the dream. Is not our waking state
equivalent to another dream, which is superimposition using my 5 different senses just on me, which I call as the world, which I call as family, which I call everything, including my body. I say that I am black in color, I am dark in color, I am fair in color. All this is my superimposition on me, and I never see that me myself, and that is where I get fooled. And we come with that ignorance, and unless that ignorance gets converted to knowledge, for which you need an effort, you need a teacher, you need someone to properly teach you. And when you have that intent, and once you understand and you are living after that, always in the mind that I am that Atma Swarupaha, Purnamaham, Aham Purnaha, Aham na Baddhaha, I am completely a free, there is nothing, I am one part in this big cosmos, like एक पत्ता जैसा है वैसा मैं भी हूँ. That's it. That Atma is that single Atma which is all around. It is there in me also. It is there everywhere also. And once that becomes the mindset, then your karma cannot touch you. Why? The karma is the movie. Karma is not the screen. Karma phala sukha dukkha happens in your mind. That is not you. It never happens in your Atma. So the moment you are maturing out from this movie to look at the screen, and you are established on the screen, you can drop the movie very easily. And once we drop the movie with that knowledge, you are now and here Mukta. Everyone is Mukta, everything is Mukta. They feel that they are not Mukta, they are Baddha, and that is what is the ignorance. It is my feeling, and my feeling can be wrong. And this is what the Shastras teach you. But it takes good amount of time to slowly, from what state each person is there, their emotional state, their mental state, their intellectual state, slowly it needs to keep going ahead. Right? Now I've given you such a big stuff where you will say that I didn't understand a lot of things. Yes, that is why we have to upgrade ourselves to understand that. And if we have to upgrade ourselves, we have to understand what are we made up of. Okay, so maybe I will slowly take you to what is our gross body, what is our subtle body. We will see it in the next time. So we will slowly start upgrading ourselves to know what we are first. And then we will say, oh, is that me? No. It is my body. My body is not me. Then I will say, this is my donkey. Will you say my donkey and me are the same? No, the moment I use the word my, it is different, correct? So when you say it is my mind, is it you? The answer is no. Is it my body? No. Is it my intellect? No. That means I am the operator of my mind. I am the operator of the intellect. So I am the screen on which my mind is playing the game. I am the screen on which my buddhi is playing the game. Including this knowledge what you are taking is reflected on your Atma, and that is what you call as I learnt or I got knowledge. That is also a superimposition. What we call knowledge, in this we got a knowledge. Means what? It is another thought which I got, which I am superimposing on the Atma. Little tough to go in. So, but I just wanted to give one major dose and slowly start getting back to reach there. Okay. So, we will continue next time. It is already 7:50. We will continue next time. I will talk about 3 bodies what we have. Correct? Sharira Traya it is called. Then Pancha Kosha we will learn. Then we will learn as 3 avasthas. Slowly we will learn all that and then say Atma is not any of this. Okay, with this we will stop it here. Madhu, if you have to say some few words, you can. Otherwise, we will close the session. Thank you, Sri Rajesh. Alja Mami, giving us one more
Not audible? Yeah, come little closer. Yeah. Yeah. Thank you for giving us one more blissful evening. You know. Now, today actually is the 25th week, Yes. another milestone, and started in month of May, and now October, the end of October today. The next month, November starting, and for all Ayyappa devotees, it's a auspicious season starting. 16th onwards, the Mandala season is going to start. And for our Ayyappa Puja, Hirandani Estate Ayyappa Puja, this is the 21st year. Swamiye Sharanamayappa. Yeah. But all these years, the 20 years, the puja, what we've been doing, this year, I think, the format is completely going to be changed. And same way what we are doing, the satsang, I think this is what there is no other option. If you see the today's situation, I don't think we will have, we'll be able to go back to the previous, the traditional way of conducting the puja. So yes, we are in the discussion stage, how we can do, what we can do, and we all will have a combined, joint discussion to figure out how we can, without compromising on our all other, the aspects, the puja aspects. But yes, the other cosmetics, approach will have to be, we have to change those things and we have to ignore it because we'll be forced to do that. So we will soon come back with a formal, the flow of the event. Maybe most probably it should be in the second, as this is what always we do, the second or third week, So we'll keep you updated on this. Yes, and Swami will guide us to do as usual in a way. Yeah. So with this, I conclude and thank you so much, Rajesh. So next week again we'll meet up. Sure. Yeah. Meet. Swamiye Sharanamayappa. Yeah. Okay then. I will end this session. Yeah. I will end the YouTube also. And again, who are connecting for the class at 8 o'clock,